अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य यूक्रेन यात्रा सम्पन्ना। यूक्रेन रूस देशमध्ये प्रवर्तमानस्य संघर्षस्य समाधानाय परस्परं वार्तावश्यकतायां बलं प्रदत्तवान् प्रधानमन्त्री मोदी। उक्तवान् यत् भारतं शान्तिस्थापनार्थं सक्रिय भूमिकां निभालयितुम् अस्ति सर्वदा सज्जम्। रक्षामन्त्री राजनाथ सिंहः वाशिंग्टन नगरे स्वीयेन संयुक्तराज्यामेरिकीयेन समकक्षेण लॉयड ऑस्टिन इत्यनेन समं द्विपक्षीयां मन्त्रणां कृतवान्। रक्षा सहयोग, औद्योगिक सहयोग, क्षेत्रीय सुरक्षादिषु अथ अन्ताराष्ट्रिय प्रकरणेषु सञ्जाता व्यापक चर्चा। केन्द्रीय गृह सहकारिता मन्त्रिणः अमित शाहस्य अद्य रायपुरस्थले अनेके कार्यक्रमाः। छत्तीसगढ़ राज्यं समेत्य तत्प्रतिवेशि राज्यानां मुख्य सचिवैः, आरक्षि महानिदेशकैः च समं कुर्यात् अन्ताराज्यीयं समन्वयोपवेशनं। वामपन्थोग्रवाद प्रभावितेषु क्षेत्रेषु आयोजयिष्यमाणं सुरक्षा विकास सम्बद्धम् उपवेशनमपि सम्बोधयेत् गृहमन्त्री। सप्तदश वयोवर्गस्य भारतीय महिला मल्ल क्रीडिका दलस्य विश्व मल्ल प्रतियोगितायां समद्भुतं प्रदर्शनं। भारतस्य महिला दलेन 5 स्वर्णपदकानि, 1 रजतपदकं, कांस्यपदकद्वयं च समेत्य 8 पदकानि समर्जितानि। स्वीयां क्रीडाभियानं च समाप्तम्। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य यूक्रेन देशस्य यात्रा सम्पन्ना। स्वीय यात्रावधौ प्रधानमन्त्री मोदी यूक्रेन देशस्य राष्ट्रपतिः ज़ेलेन्स्की इत्येषः द्विपक्षीय सहयोग समेधनम् उद्दिश्य सहमतिं प्रकटितवन्तौ। वार्तावधौ नेतृद्वयेन अन्ताराष्ट्रिय विधीनाम् अनुपालन पुरस्सरं सहयोग समेधने स्वीया प्रतिबद्धता प्रकटिता। तावत् प्रधानमन्त्रिणा मोदी इत्यनेन अथ यूक्रेन देशस्य राष्ट्रपतेः मध्ये समाचरिते प्रतिनिधिमण्डलस्तरीये द्विपक्षीयोपवेशने देशद्वयमन्तरा सन्धिपत्रचतुष्टयं हस्ताक्षरितं गतम्। अत्रान्तरे प्रधानमन्त्री मोदी यूक्रेन देशे निवसता तेन भारतीयेन समं मेलनं कृतवान्, ये खलु भारतीय संस्कृति भाषामधिकृत्य अध्ययनं समाचरन्तः सन्ति। यूक्रेन रूस देशयोः मध्ये प्रवर्तमाने संघर्षमध्ये प्रधानमन्त्री नरेन्द्र मोदी यूक्रेन देशस्य धरातः शान्तिसन्देशं प्रकाशितवान्। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् सम्प्रभुतायाः, क्षेत्रीयाखण्डतायाः च सम्मानम् अस्माकं कृते सर्वाधिकं महत्त्वपूर्णम् अस्ति, अथ वयम् एतस्य समर्थनं कुर्मः। प्रधानमन्त्री मोदी यूक्रेन देशस्य राष्ट्रपतिं वोलोडिमिर ज़ेलेन्स्की इत्यमुं मिलितवान्, अथ उक्तवान् यत् भारतं शान्तिप्रयासे सक्रिय भूमिकां निभालयितुं सदैव सज्जम् अस्ति। यूक्रेन देशस्य राष्ट्रपतिना समं समाचरितात् द्विपक्षीयोपवेशनात् प्राक् प्रधानमन्त्री नरेन्द्र मोदी कीव स्थले महात्मा गान्धेः प्रतिमायां पुष्पाञ्जलिम् अपि अर्पितवान्। रक्षामन्त्री राजनाथ सिंहः वाशिंग्टन नगरे स्वीयेन संयुक्तराज्यामेरिकीयेन समकक्षेण लॉयड ऑस्टिन इत्यनेन समं द्विपक्षीयां मन्त्रणां कृतवान्। उभाभ्यां रक्षा सहयोग, औद्योगिक सहयोग, क्षेत्रीय सुरक्षादिषु अथ अन्ताराष्ट्रियेषु अन्येषु अपि प्रकरणेषु व्यापक चर्चा विहिता। नेतृद्वयेन तावत् क्वाड, इंडो पैसिफिक, मैरीटाइम डोमेन अवेयरनेस इत्यादृशानाम् अपि योजनादीनां कार्यान्वयनपराः प्रगतिः विशेषतः प्रशंसिता अपि। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः त्रिदिनात्मिकीं यात्राम् उद्दिश्य गतरात्रौ रायपुरस्थलं प्राप्तवान्।
छत्तीसगढ़ राज्यस्य मुख्यमंत्री विष्णुदेव सायः केन्द्रीय गृहमन्त्रिणः अमितशाहस्य विमानपत्तनस्थले स्वागतं समाचरितवान्। तावत् अद्य केन्द्रीय गृहमन्त्रिणः अमितशाहः प्रभु महाप्रभु वल्लभाचार्यस्य आश्रमं गच्छेत्। सममेव तदीयः रायपुरस्थले अद्य अनेके कार्यक्रमाः निर्धारिताः सन्ति। अत्र क्रमे छत्तीसगढ़ राज्यं समेत्य तत्प्रतिवेशि राज्यानां मुख्यसचिवैः आरक्षिमहानिदेशकैः च समम् अन्ताराज्यीयं समन्वयोपवेशनं कुर्यात् गृहमन्त्री। वामपन्थोग्रवाद प्रभावितेषु क्षेत्रेषु आयोजयिष्यमाणं सुरक्षा विकास सम्बद्धम् उपवेशनमपि गृहमन्त्री सम्बोधयेत्। केन्द्रीय स्वास्थ्य मंत्री अथ भाजपा इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डा राष्ट्रीय चिकित्सा योगम् आश्रित्य राष्ट्रीय चिकित्सा पंजिका विकुञ्जलस्य उद्घाटनं कृतवान्। तेन राष्ट्रीय स्वास्थ्य प्राधिकरणेन राष्ट्रीय चिकित्सा योगेन च आरभ्यमाणा एषा परियोजना ऐतिहासिकी निरूपिता अथ उक्तं यत् प्रयासः एषः स्वास्थ्य क्षेत्रे उत्कृष्टं योगदानं कुर्यात्। राष्ट्रियान्तरिक्ष दिवसावसरे गतदिने प्रयागराजस्थलस्य झूसी स्थिते श्री स्वामी नरोत्तमानंद गिरि वेद विद्यालये वेदाध्ययने रताः छात्राः उत्साहपूर्वकं देशस्य प्रथमं राष्ट्रियान्तरिक्ष दिवसं परिपालितवन्तः। अत्रावसरे वेदविद्यालयस्य वैदिकछात्राः अन्तरिक्ष प्रौद्योगिकी अनुप्रयोगैः सममेव अन्तरिक्षेण सम्बद्धेषु विभिन्नेषु विषयेषु भाषण निबन्धादि प्रतियोगितामाध्यमेन अन्तरिक्षविषये ज्ञातवन्तः। सहैव वैदिकछात्राः ब्रह्माण्डरहस्यान् जानन्तु तदर्थं भारतीय चन्द्रयान 3 इत्येतस्य चन्द्रतले सफलतापूर्वकम् अवतरणपरं रोमाञ्चकरं दृश्यमपि प्रदर्शितं गतम्। उज्जैन स्थितस्य महर्षि सांदीपनि राष्ट्रीय वेद विद्या प्रतिष्ठानस्य निर्देशानुसारम् आयोजिते एतस्मिन् कार्यक्रमे वैदिक विद्वांसः छात्रान् प्रबोधितवन्तः यद् वेदेषु सकल विद्यानां सूत्रमस्ति वर्णितम्। भारतीयान्तरिक्षानुसन्धान संघटनस्य प्रमुखः डॉक्टर एस सोमनाथः अपि उज्जैन नगरे प्रकाशिते स्वीये एकस्मिन् वक्तव्ये प्रतिपादितवान् यत् वेदेषु अन्तरिक्ष विज्ञानस्य सिद्धान्ताः वर्णिताः सन्ति। संस्कृत सप्ताहस्य उपलक्ष्ये अधिविश्वम् अनेके कार्यक्रमाः समायोजितं गताः। अत्रान्तरे सेप्टेम्बर् मासस्य 21 दिनाङ्के पाणिनिकन्या महाविद्यालये अपि संस्कृत सप्ताहस्य शुभारम्भः सञ्जातः, यत्र विद्यालयस्य 7म कक्षां यावत् कन्याः कविता प्रतियोगितायां भागं गृहीतवत्यः। अन्ते तावत् आचार्याणाम् उद्बोधनेन समम् एतस्य कार्यक्रमस्य समापनम् अभवत्। त्रिभिः केन्द्रीय संस्कृत विश्वविद्यालयैः सम्मिल्य ऑगस्ट मासस्य 22तः 23 दिनाङ्कं यावत् AICTE इत्यस्य परिसरे द्विदिवसीयः उत्कर्षमहोत्सवः आयोजितं गतः। उत्कर्षमहोत्सवे एतस्मिन् अनेकानि विशिष्टानि सत्राणि अनुष्ठितानि आसन्, यत्र संस्कृत विश्वविद्यालयीयाः कुलपतयः, कुलपतिचराः, विविध विभागाध्यक्षाः, विद्वांसः, गणमान्याः, प्राध्यापकाः, शोधच्छात्रादयः च उपस्थिताः आसन्। तत्र तावत् भारतीय ज्ञानपरम्परायाः स्थितिः, अग्रिमदिशा च व्यापकतया चर्चिता जाता। अस्मदीयः सहयोगी डॉक्टर नारायण दत्त मिश्रः केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिं प्रोफेसर श्रीनिवास वरखेड़ीं सम्मिल्य एतस्मिन् विषये लघुसंवादं विहितवान्।
वयं स्मः उत्कर्षसमारोहे यत्र साम्प्रतं विराजते अस्मत्समक्षं केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिः प्रोफेसर् श्रीनिवास वर्खेडिवर्यः। महोदय, अहं ज्ञातुकामः यत् कथमिव वस्तुतः भारतीयज्ञानपरम्परायाः यद् मूलमस्ति संस्कृतं तस्य उत्थानार्थं किं किं क्रियमाणमस्ति, वस्तुतः केन्द्रीयसंस्कृतविश्वविद्यालयेन किं किम् आचर्यमाणमस्ति? विश्वविद्यालयस्य द्वारा एका योजना IKS विङ्ग् इत्यनेन सह क्रियते, यत्र न्यायवेदान्तमीमांसादिशास्त्राणि गुरुकुलेषु अधीतवन्तः छात्राः ते IIT IIM NIT सदृशसंस्थासु गत्वा वर्षद्वयं ते समयं यापयित्वा तेन स्वशास्त्रस्यापि विनियोगं पश्येयुः, तैः सह कार्यमपि कुर्युः, शोधकार्यम्। एतादर्थं विशेषतः छात्रवृत्तिः 60,000पर्यन्तं छात्रवृत्तिः प्रतिमासं दीयते। तदर्थं विशिष्टाः छात्राः इदानीं चिताः भविष्यन्ति। आजीविकाक्षेत्रे भारतीयज्ञानपरम्परायाः वस्तुतः यद् अध्ययनम् अध्यापनं च जायते तस्य वस्तुतः भवान् कथमिव प्रवर्तनं वीक्षते? वस्तुतस्तु संस्कृतक्षेत्रे शिक्षावृत्तिमात्रं वर्तते इति जनाः चिन्तयन्ति, परन्तु शिक्षावृत्तिम् अतिरिच्यापि शिक्षकवृत्तिम् अतिरिच्यापि नैकेषु क्षेत्रेषु इदानीं भारतीयविद्याम् अधिकृत्य वृत्तयः उपलभ्यन्ते। अनुवादक्षेत्रे वर्तते, टेक्नालजी क्षेत्रे वर्तते, अन्येषु वैद्यकादिक्षेत्रेषु, प्रबन्धनक्षेत्रेषु, एतेषु क्षेत्रेषु संस्कृतछात्राः किमर्थं न प्रवेशेयुः? विधिक्षेत्रेपि वकीलाः किमर्थं न भवेयुः? परामर्शकाः किमर्थं न भवेयुः? नाट्यक्षेत्रे, मनोरञ्जनक्षेत्रे नटाः किमर्थं न भवेयुः? निर्देशकाः किमर्थं न भवेयुः? अतः सर्वेषु एतेषु क्षेत्रेषु वृत्तिकरी विद्याव्यवस्थां यदि संस्कृतविश्वविद्यालयाः कुर्वन्ति तर्हि वृत्तयस्तु सन्त्येव इति मे भाति। महोदयेन उक्तं यत् कथमिव संस्कृतक्षेत्रं भारतीयज्ञानपरम्परया वस्तुतः समृद्धतरं सम्भवेत् इति। अहं दृश्याङ्कनकारेण भीमसिंहेन सह नारायणदत्तमिश्रः, DD न्यूज़। उत्कर्षाख्ये हि विशिष्टे विचार विश्लेषणात्मके महोत्सवे न केवलं चर्चासत्राणि एव मुख्यास्पदत्वम् अभजन्त, प्रत्युत तत्र सांस्कृतिकाः कार्यक्रमाः अपि सर्वेषाम् आकर्षणकेन्द्रत्वं समायातः। तत्र विशेषतः ताण्डवनृत्यप्रस्तुतिः एकत्र सर्वान् व्यमोहयत्। तत्रत्येषु सांस्कृतिककार्यक्रमेषु नवग्रहान् समाश्रित्य तु अनुष्ठिता नृत्यप्रस्तुतिः अत्यन्तं मनोहारिणी, साङ्केतिकरीत्या च भारतीयज्ञानविज्ञानदिशि प्रबोधयन्ती आलक्षिता। पश्यामः तम् एव नृत्यप्रस्तुतिविशेषम्। आदित्याय च सोमाय मंगलाय बुधाय च शुक्रशनिभ्यश्च राहवे केतवे नमः। श्रयाम्यहं मङ्गलवारं भूमिकुमारं भारं भारं गङ्गारगमाश्रयाम्यहम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।